ओम जुबा सुबासः परिमित आगात स उश्रेयान् भवति जायमानः गन्धेयासः कवयः उदयन्ति स्वाध्यो मनसा देवयन्तः। प्रातर्धियानो रात्रि कृतं पापं नश्यन्ति सायं प्रातः प्रबुज्ञानो आपं भवति निशितिर्म तुर्यं सन्ध्यानां जपत्वा वाक् सिद्धिर्भवति नूतनायां प्रतिमायां जपत्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जपत्वा प्राणानां प्रतिष्ठा भवति स्वभौमाख्यां महादेवी सान्निधौ जपत्वा महामृत्युं तरति स्वमहामृत्युं तरति य एवं वेदम् इतुपनिखनः। ॐ गणपतिर्जयति यस्य नवानमन्त्रस्य ब्रह्मा विष्णु रुद्र मरीषिः गायत्री छन्दांसि महाकाली महालक्ष्मी महासरस्वती देवता ऐं बीजं शक्तिं श्रीं कीलकं महाकाली महालक्ष्मी महासरस्वती जपे जपे विनियोगः नवान्ने विनियोगः काली महालक्ष्मी स्थिरो भव पीतभंग भव वाचवन पृथ्वी भव सुखः अग्ने पुरीख वाहनः ॐ श्रेष्ठते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमस्यो व्यातम् एखान्निखानां ॐ मैखानां सर्वलोकं मैखानां मजलनां घण्टां सुरा काण्डात् काण्डात् सेविमार्दनि जवाश्च मे फलाश्च मे दुर्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे प्रणवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पताम् सीतां स्वतुल्य प्रभां गौरी देहसमोद्भवं त्रिजगता ॐ कृष्णं मृतं मृत्यं च हिरण्येन मनु सोम्भाति ॐ ह्रीं अक्षमालिकायै नमः। ॐ माले महामाये सर्वशक्ति स्वरूपिणी चतुर्वर्गस्त्वयि तस्मान् सिद्धिदा भव। अविघ्नं कुरु माले त्वं गृह्णामि दक्षिणे करे जपकाले ओम सिंधोरिव प्राध्वने सुघ नासो बात प्रमियः पतयन्ति यहवाः घृतस्य धारा अरुखोन बाजी काष्ठा भिन्दुन्नूर मिमिः पिबनमानः। अक्षत लिया पुष्पाक्षत। ओम मनो ज्योतिर्जुक्तामाजस्य बृहस्पति जग्मं तनोतृष्णं यज्ञगुं सैमं दधात विश्वे देवा स यः माद्यान्ताम् ओम प्रतिष्ठा। ओम विनायकादि पंचदेवता नवदुर्गा नवचंडिका नवग्रहादि दिक्पाल वाहना अस्त्रादि देव सहित सांग सायुध सवाहन सपरिवार ओम भूर्भुवस्वर भगवती श्री दुर्गे यहा गच्छ यह तिष्ठ इह सन्निधे सन्निधे अत्रा अधिष्ठानं कुरु कुरु सर्व मम सर्वोपचार सहितां पूजां गृहान गृहान स्वाहा। ओम शांति कलश यहाँ गच्छ यह तिष्ठ ओम शांति कलशाय नमः पंचोपचारैः। भगवती के ऊपर ओम शांति कुंभ महाभाग सर्वकाम फलप्रद पुष्पं गृहाण शुभं यक्ष देवाधार नमोस्तुते। एक पुष्पांजलि ओम शांति कलशाय नमः। फूल अक्षतलक ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधम त्वमजासि गर्भधम। ओम कलशाधिष्ठित गणेश यहाँ गच्छ तिष्ठ ओम कलशाधिष्ठित गणेशाय नमः। ओम एकदंतं महाकाय लंबोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहम्। एक पुष्पांजलिः ओम कलशाधिष्ठित गणेशाय नमः। ओम वरुण यहाँ गच्छ तिष्ठ ओम वरुणाय नमः। घी are देबै ने, घी are दियौ ने तो लगले जरि जेतै। ओम वरुणस्योत्तम भवनसि वरुणस्य सकम्भसर्जनिष्ठो वरुणस्य ऋतसदन्यसि वरुणस्य ऋतसदनमसि वरुणस्य ऋतसदनमासीत्। एक पुष्पांजलि ओम वरुणाय नमः। पुष्पक्षतम् ओम आ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामाराष्ट्रे राजन्यः सुरभ्यज्योति व्याधि महारथो जायतां दोग्धिर्धेनुर्गूढा नड्वानासु सप्ति पुरंधिरि उखा जिष्णुरथेष्ठाः सभेयो जुवास्य यजमानस्य वीरो जायतां निकामे निकामेन पर्जन्यो बर्खत फलवत्यो न उखद्या पच्यन्तां योगक्षेमो न कल्पताम्। ओम भूर्भुवस्वर ब्रह्मणि आगच्छ तिष्ठ ओम ब्रह्मणे नमः। भगवान् ते रक्षा सदा भुवमनामिकाभ्यां नमः। खरगपुर गदाधि हंसास्त्रान्ति। करपल्लव सरंगनितय रक्ष सर्वसे ओम कनिष्ठिता बिहाम नमः। ओम सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते दुर्गे देवी ओम कर तल तल पृष्ठा बिहाम नमः। आरती स्टार्ट होगी तभी होगा। अभी पूजा तो चल रहा है। हाँ। चंडिके रक्ष दक्षिणे ब्राह्मणाथ ओम पद्मजोनि चतुर्मूर्तिर्वेदवासा पितामह यज्ञाध्यक्ष चतुर्वक्त्र तस्मै नित्यं नमो नमः। एक पुष्पांजलिः पुष्पाक्षतम्। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वरा स्वरा नमोस्तुते। ओम भूर्भुवस्सुः भगवती दुर्गे या गच्छ ओम दुर्गाये अपन जो ओम देवी प्रपन्नाते हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि वायवेशं त्वमेश्वरी देवी चराचरस्य। एक पुष्पांजलि ओम दुर्गायै नमः। पुनः खड्गां चक्रदेशु चापपरिधान् शूलं भुशुण्डं शिरा शङ्खं सङ्गदतिं खरत्रिनयनां सर्वाङ्गभूषाभृतां नीलाश्मदुतिमास्य पाददशगां शिवे महाकालिकां यामास्त्वपिते हरो कमलजो हन्तुं आश्विने मासे शुक्ले पक्षे प्रतिपद तिथौ एतद् ग्राम वासिनां मानानां गोत्राणां सकल एतद् ग्राम वासिनां राज्यायु भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोस्तुते। ओम भूर्भुवस्सुः भगवती श्री दुर्गे यः गच्छ यः तिष्ठ। पुष्पे भवेत्वा ओम आगच्छ चंडिके देवी अष्टाभि सप्तभि सह पूजाभागं गृहामेवं सारेभ्यः इह कल्पय। ओम आगच्छ त्वं महाभागे सर्वकल्याण हेतवे मम शत्रु विनाशाय शंकर प्राण दायिनी इदम आवाहन पुष्पं साङ्गसायुध सवाहन सपरिवाराय दक्ष विनाशाय महाघोराय योगिनी पुष्परिताय भद्रकाल्यै सर्व शक्ति स्वरूपिण्यै ओम ह्रीं भगवती श्री दुर्गायै नमः। पुनः पुष्पं वैश्वाच समाजेनां वैश्वहमुत्पन्नो धनिनां कुले पुत्रकाले गिरस। तस्य लोभादसादिभिः धने पुत्रे राजाय धनं वनव्यायुगे निष्पराप्तबन्धुगे सोऽहं पुत्राणां कुशला कुशलानिनां प्रभृति स्वजनानां सदानां प्राप्तसन्धिः क्षेमं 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 हि केनु साम्बदं कथं केनु सद्विता दुर्विता किं मे सुधा। राजवाच योनिरसोपालोचे पुत्रदारादिधनः तेषु किं भवता मानसा विष्णुवाच एतेकमेतदा प्राह भवान् सुमद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः ये सञ्ज पितृसनेहं धनुर्धे निराकृतः प्रतिस्वजनहार्दं च हरिते किमे मे मनः किमे तन्नाभिजानामि जानन्नपि महामते यत् प्रेम प्रबलं चितं विगुणेष्वपि बन्धुषु तेषां कृते निःश्वासो दौर्मनस्यं जायते करोमि किं न यत्र मनस्ते पितृनिष्ठुरं। मार्कण्डेयोवाच ततस्तौ सहितो विप्रतो मुनि समुपस्थितौ समाधीनां वैष्णव पार्थिव।